ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र संज्ञाप्रकरणम् इति प्रकरणे वयं स्मः। तस्य 14 पाठः गतपाठः प्रवृत्तः। नैव 14 न 15 पाठः गतपाठः प्रवृत्तः। तस्मिन् 15 पाठे अस्माभिः तस्यादित उदात्तमर्थहर्स्वम् इति सूत्रस्य विषयः पठितः। तत्सूत्रस्थः विचारः पठितः। स्वरितस्य आदौ अर्धम् उदात्तं बोध्यम्, उदात्तं तु परिशेषात् अनुदात्तं, तस्य च उदात्तस्वरितपरत्वे श्रवणं स्पष्टम्, अन्यत्र तु उदात्तश्रुतिः प्रातिशाख्ये प्रसिद्धा। क्व वोश्वाः रथानां येराः शतचक्रं यो ह्यः इत्यादिषु अनुदात्तः, अग्निमीळे इत्यादौ उदात्तश्रुतिः। ततः एतावान् विषयः अस्माभिः सूत्रस्थः पठितः। ततः सः नवविधोऽपि प्रत्येकम् अनुनासिक अननुनासिकत्वाभ्यां द्विधा। नाम सः कः? सः अच्, यः नवप्रकारकः अस्माकं सविधे लब्धः। नवप्रकारकः कथं लब्धः इति चेत् उदात्तह्रस्वः, अनुदात्तह्रस्वः, स्वरितह्रस्वः। एवमेव उदात्तदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घः। एवमेव प्लुतदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घश्च इति एवं प्रकारेण तत्र नवभेदाः दृष्टाः। तस्य अनुनासिकपक्षे अननुनासिकपक्षे च इतोपि नाम पक्षद्वयेपि आहत्य 18 भेदाः भवन्ति इति कश्चन विषयः अस्माभिः गतपाठे आरब्धः। तदर्थं मुखनासिकावचनोनुनासिकः इति एतस्य सूत्रस्य पदविभागमात्रं गतपाठे अस्माभिः दृष्टम् आसीत्। तद् किञ्चिदिव अत्र वयं संस्मृत्य अग्रे गच्छामः। मुखनासिकावचनोनुनासिकः इत्यत्र मुखनासिकावचनः इति एकं पदं प्रथमाविभक्तेः एकवचनान्तं भवति। अनुनासिकः इति अपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। एवञ्च प्रकृते सूत्रस्य अस्माभिः पदपरिचयः तु दृष्टः। इदानीं पदविग्रहः ज्ञातव्यः वर्तते। तदर्थं व्याख्याता अनुसर्तव्या वर्तते। इदं सूत्रम् अनुनासिकसंज्ञाविधायकं सूत्रं भवति इति वयं जानीमः। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति यदुक्तं तत्र संज्ञासूत्रत्वेन इदं प्रथमं तत्र परिगण्यते। नाम इमानि सर्वाणि अपि संज्ञासूत्राणि अथवा इदं प्रकरणं। तर्हि अनुनासिकसंज्ञाविधायकम् इदं सूत्रम् अधुना पठ्यमानम् अस्ति। अनुनासिकः स्वरः शास्त्रे विधीयते, व्यवह्रियते, व्यवहारेपि नाम प्रयोगः अपि तस्य अनुनासिकस्य भवति। तत्र प्रत्याहारसूत्रेषु लण् इत्यस्मिन् सूत्रे लकारोत्तरवर्ती अकारः यः वर्तते सः अपि अनुनासिकः भवति इति अस्माभिः विषयः पठितः। एवमेव तत्र अनुनासिकवर्णं पठित्वा आचार्यः पाणिनिः विविधानि प्रयोजनानि साधयति। तत्सर्वं वयम् अग्रे ज्ञास्यामः, अग्रे पठिष्यामः। अनुपदमेव विषयः स्फुटः भविष्यति। एवमेव एते स्वराः
ये भवन्ति ते निरनुनासिकाः। निरनुनासिकाः नाम अननुनासिकाः। अननुनासिकाः नाम ये अनुनासिकाः न भवन्ति ते इत्यर्थः। अतः ते अनुनासिकरहिताः वर्णाः निरनुनासिकाः अथवा अननुनासिकाः उच्यन्ते। परन्तु एतेन सूत्रेण अस्माभिः ज्ञास्यते यत् कः अनुनासिकवर्णः भवति। अनुनासिकस्य परिचयः यदि ज्ञातः, अनुनासिकस्य स्वरस्य यदि परिचयः ज्ञातः, तर्हि अननुनासिकस्यापि परिचयः स्वतः एव लब्धः भवति इति। एवं खलु। पश्यन्तु व्याख्यायां कथं विग्रहस्य आरम्भं करोति इति चेत् मुखसहिता नासिका मुखनासिका इति। एवं किल। शाकपार्थिवादित्वात् सहितपदस्य लोपः नाम मुखनासिका। अस्माभिः एकस्य समग्रस्य समस्तपदस्य निर्माणं कर्तव्यं वर्तते। तत् समस्तपदं किं? मुखनासिका वचनः इति अस्ति तत् समस्तपदं। तत्र मुखसहिता नासिका, मुखनासिका, तत्रापि आदौ मुखनासिका एतावतः समुदायस्य पदविभागः अथवा विग्रहः ज्ञातव्यः वर्तते। तत्र कः समासः इति ज्ञातव्यं वर्तते। ततः मुखनासिका वचनः इति सर्वस्य समग्रस्यापि समस्तपदस्य अर्थः अस्माभिः ज्ञास्यते। तर्हि मुखनासिका इत्यस्य विग्रहः उच्यते। पश्यन्तु, ध्यानेन पश्यन्तु। मुखसहिता नासिका इति विग्रहः अस्ति। कस्य? मुखनासिका इत्यस्य। एवं खलु। तर्हि मुखसहिता नासिका मुखनासिका भवति इति उच्यते भवता। तर्हि मध्ये विग्रहे सहिता इति यः शब्दः प्रयुक्तः, सः शब्दः कुत्र गतः? मुखसहिता नासिका। अत्र सहिता इति शब्दः यः प्रयुक्तः, सः कुत्र गतः? सः अपि समासे श्रूयेत खलु। मुखसहिता नासिका अथवा मुखसहितनासिका, एवं रीत्या समासे अपि तस्य श्रवणं स्यात् इति चेत् सत्यं। परन्तु अत्र अस्ति काचिद् विशिष्टा व्यवस्था। कथयति, अग्रे पश्यन्तु। शाकपार्थिवादित्वात् सहितपदस्य लोपः इति। तत्र एकं वार्तिकम् अस्माभिः पठिष्यते। तत्पुरुषप्रकरणे तद्वार्तिकम् एवं भवति। कथं भवति? शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति तद्वार्तिकं भवति। तस्य वार्तिकस्य अर्थः कः? सामान्येन एव अत्र तस्य अर्थः चर्च्यते। अत्र मुखनासिकावचनस्य मुखनासिका इति पदस्य अवगमनाय तावदेव। विशेषेण तु तस्य अर्थः तत्पुरुषसमासप्रकरणे अस्माभिः चर्चयिष्यते। नाम शाकपार्थिवादिः एकः गणः वर्तते। केषां गणः अस्ति इति चेत् शब्दानां गणः वर्तते। तत्र केचन शब्दाः पठ्यन्ते। के ते शब्दाः ते तु तत्रैव ज्ञास्यन्ते। तदा एव ज्ञास्यन्ते यदा अस्माभिः इदं वार्तिकं पठिष्यते। उदाहरणाय तत्र एकः शब्दः पठ्यते, शाकपार्थिवः। तत्र तस्य विग्रहः क्रियते। कथं? शाकप्रियः पार्थिवः शाकपार्थिवः। एवं विग्रहं कृत्वा तत्र पदद्वयमस्ति। शाकप्रियः इति एकं पदं वर्तते, पार्थिवः इति द्वितीयं पदं वर्तते। अत्र एकं नाम प्रथमं यत् पदं वर्तते शाकप्रियः, तस्य पदस्यापि पदद्वयेन निर्माणं जातं वर्तते। एकः शाक इति, अपरः एकं पदं शाकम् इति, अपरं पदं प्रियः इति, शाकप्रियः। तयोः मध्ये अपि समासः जातः अस्ति। अतः तस्य प्रथमस्य पदस्य यद् उत्तरपदं वर्तते, नाम यद्वितीयं पदं वर्तते, नाम शाक एतदनन्तरं यत् पदं प्रियः इति वर्तते, तस्य एतेन वार्तिकेन लोपः भवति।
तर्हि किम् अवशिष्यते? किम् आसीत् पूर्वं? शाकप्रियः पार्थिवः इति आसीत्। प्रिय इत्यस्य लोपः कृतः। तर्हि किम् आयाति? शाकपार्थिव इति आयाति। रूपं सिद्ध्यति शाकपार्थिवः। अतः एवम् उत्तरपदलोपव्यवस्थाम् अवगत्य वयं तत्र शाकपार्थिव इत्यस्य कम् अर्थम् अवगच्छामः? शाकस्य पार्थिवः इति अर्थं नावगच्छामः, परन्तु शाकप्रियः पार्थिवः एषः, नाम एषः तादृशः पार्थिवः वर्तते, अस्य शाकानि प्रियानि सन्ति इत्यर्थः। नाम यः उत्तरपदलोपः तत्र जातः, यस्य उत्तरपदस्य लोपः तत्र जातः वर्तते, तस्य तद् लुप्तं पदम् आश्रित्य वयं तस्य समग्रस्यापि समस्तपदस्य अर्थनिर्णयं कुर्मः। अत्रापि तादृशी एव स्थितिः अस्ति। पश्यन्तु ध्यानेन। मुखनासिका, अत्र विग्रहः कथं क्रियते? मुखसहिता नासिका इति विग्रहः क्रियते। तत्र मुखनासिका इत्यस्य शब्दस्य शाकपार्थिवादिगणे पाठः क्रियते। तत्र एषः शब्दः पठ्यते। तस्मिन् गणे पाठसामर्थ्यादेव एतेन वार्तिकेन केन? शाकपार्थिवादीनां सिद्धये, नाम शाकपार्थिवादयः सन्ति ये शब्दाः, तेषां सिद्धये, नाम तेषां सिद्ध्यर्थम् उत्तरपदलोपस्य उपसङ्ख्यानं, नाम यद् उत्तरपदं भवति तस्य लोपस्य कथनं कर्तव्यम् इत्यर्थः। समीचीनम्। अतः अत्रापि वयं मुखसहिता नासिका इत्यत्र मुख इत्यस्य कृते यद् उत्तरपदं वर्तते नासिका, अथवा मुख एतस्मात् यत् अग्रे पदं वर्तते उत्तरपदत्वेन यद् राजते नासिका इति, तस्य लोपं कुर्मः। क्षन्तव्यः, नासिका इति न, सहिता इति। मुखसहिता नासिका। मुखशब्दाय उत्तरपदत्वेन तिष्ठति यः शब्दः अथवा यत् पदं सहिता इति, तस्य लोपं कुर्मः। अतः किम् अवशिष्यते आहत्य? मुखनासिका इत्येव आहत्य तत्र अवशिष्यते। समीचीनम्। एवञ्च एतस्य रूपस्य तत्र सिद्धिः जायते। तदेव उक्तवान्। पश्यन्तु, व्याख्यानं पुनः पश्यन्तु। मुखसहिता नासिका, मुखनासिका शाकपार्थिवादित्वात् सहितपदस्य लोपः। सहित इति पदस्य नाम सहिता इत्यत्र तत्र नाम समस्तपद नाम विवरणवाक्ये यः सहित इति शब्दः तत्र श्रूयते तस्य लोपः भवति इत्यर्थः। समीचीनम्। इति तु मुखनासिका इति एतावतः समुदायस्य अस्माभिः अर्थः अत्र ज्ञातः। इदानीं मुखनासिका, समस्तपदं तु अस्माकं सविधे मुखनासिका एतावदेव नास्ति खलु। मुखनासिका वचनः एतावान् अस्माकं सविधे अत्र समस्तपदं वर्तते। अतः मुखनासिका वचनः इति तत्र पदत्रयात्मकं समस्तपदम् अस्माभिः साधनीयं वर्तते। तत्र द्वयोः एव पदयोः एतावता अस्माभिः अर्थज्ञानस्य स्पष्टता कृता। नाम मुखसहिता नासिका, मुखनासिका इति। समीचीनम्। अग्रे कथयति। इदानीं वचनशब्दः अपि योजनीयः अस्ति अस्मिन् समस्तपदे। परन्तु तदर्थम् आदौ कः नाम वचनः अथवा वचनशब्दस्य कः अर्थः तज्ज्ञातव्यं खलु। तद् कथयति अग्रे। उच्यते, उच्चार्यते इति वचनः। कः नाम वचनः? यः उच्यते। मुखात् यस्य वयं वैखरीमाध्यमेन प्रकटनं कुर्मः अथवा यद् उच्यते, वच परिभाषणे इति धातुः भवति। अथवा यद् उच्चार्यते, यस्य उच्चारणं कुर्मः, सः वचनः भवति। कथयति अग्रे। कर्मणि ल्युट् ज्ञायते। नाम वचनः इत्यत्र कर्मार्थे ल्युट् प्रत्ययः विहितः वर्तते। समीचीनं। तत्र
वच् इति धातोः एव ल्युट् प्रत्ययः भवति। ल्युट् प्रत्ययः केन सूत्रेण भवति तत्सर्वं वयं कृदन्तप्रकरणे पठिष्यामः अग्रे। अतः वच् ल्युट्, ल्युटः यु इति शेषः भवति। वच् यु, यु इत्यस्य स्थाने एकं सूत्रम् अस्माभिः पठिष्यते। युवोरनाकौ तेन सूत्रेण अनादेशः भवति। अना इति अकारान्तः सः आदेशः अना इति। तर्हि तस्य अना इति अवशिष्यते। वच् अना मेलनयामः यदि वचन इति सु सस्य ऋत्विसर्गे वचनः इति सिद्ध्यति। अस्तु, वचनः इत्यस्यापि अर्थः ज्ञातः। मुखनासिका इत्यस्यापि अर्थं दृष्ट्वा आगताः अधुनैव वयम्। अग्रे कथयति, मुखनासिकया वचनः, मुखनासिका वचनः भवति। समग्रां पङ्क्तिं न व्याख्यातवान् अहम् एतावता, व्याख्यातुः, परन्तु किम् अग्रे सः विग्रहं कथं करोति नाम मुखनासिका वचनः इति समग्रस्य पदस्य विग्रहं कथं करोति चेत् मुखनासिकया वचनः मुखनासिका वचनः भवति इति। नाम तृतीयान्ततया विगृह्यते। मुखनासिकया इति तृतीया विभक्तेः एकवचनम् अस्ति। कथयति, मुखनासिकया वचनः इति कर्तृकरणे कृता बहुलम् इति तृतीया समासः। इदं समासविधायकं सूत्रम् अपि अस्माभिः अग्रे पठिष्यते। अग्रे नाम तत्र तत्पुरुषसमासप्रकरणे पठिष्यते। तृतीया तत्पुरुषसमासवेलायां पठिष्यते। कर्तृकरणे कृता बहुलं नाम कर्तरि अथवा करणे या तृतीया वर्तते अथवा यत् तृतीयान्तं पदं वर्तते तस्य कृदन्तेन सह समासः भवति इति। आम्, तर्हि अत्र मुखनासिकया इति तृतीयान्तं पदं वर्तते, तस्य वचनः इत्यनेन सह समासः भवति। मुखनासिका वचनः इति प्रयोगः सिद्धः भवति इत्यर्थः। समीचीनम्। अतः कर्तृकरणे कृता बहुलम् इति तृतीया समासः अत्र भवति। नाम समासानन्तरमेव मुखनासिका वचनः इति लभ्यते। समासस्य तु क्षेत्रं विस्तरेण अस्माभिः समासप्रकरणे एव ज्ञास्यते। भवतां यत्किञ्चित् ज्ञानं पूर्वं स्यादेव समासस्य इति कृत्वा किञ्चित् श्रवणम् अत्र कर्तुं शक्यते। विशेषेण तत्र समासपरिचयस्तु अस्य च सूत्रस्य परिचयस्तु समासप्रकरणे भविष्यति। समीचीनं। तदेतदाह नाम कथयति, किं कथयति नाम मुखसहिते इत्यादिना नाम एतावतीं व्यवस्थां ज्ञात्वा दृष्ट्वा विग्रहादिकं सर्वं मनसि परिकल्प्य तत्र सूत्रार्थं कथयति। कः ग्रन्थकारः? पश्यन्तु, मूले पश्यन्तु, मुखसहितनासिकया इति। स्पष्टतार्थं तत्र मुखसहितनासिकया इति उक्तवान्। नाम तत्र सहित इत्यस्य समासे अस्माभिः यः लोपः कृतः आसीत् सः अत्र तेन प्रदर्श्यमानः वर्तते। तस्य शब्दस्य प्रयोगः अत्र प्रदर्श्यमानः वर्तते। नाम मुखसहितनासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः स्यात्। अत्र भवताम् एषापि जिज्ञासा स्यात्। का? नाम सहित इति पदस्य तु लोपः भवति। शाकपार्थिवादीनाम् उत्तरपदलोपस्य उपसंख्यानम् इति यदुक्तं, तर्हि कथं दीक्षितः सूत्रार्थे मूले लिखति तत्र मुखसहितनासिकया इति चेत् सत्यम्। एतादृशी यदि जिज्ञासा मनसि जायमाना अस्ति तर्हि सा जिज्ञासा भवतां स्वाभाविकी। तदर्थं सद्यः इदं शृण्वन्तु यत् उत्तरपदलोपव्यवस्था एषा विकल्पेन भवति। शाकपार्थिवः इत्यपि प्रयोगः भवति, शाकप्रियपार्थिवः इत्यपि प्रयोगः भवति। तद्वयं तत्पुरुषसमासप्रकरणे एतद्वार्तिकपठनसमये एव
ज्ञास्यामः। एवमेव अत्रापि मुखसहिता नासिका अथवा मुखसहितनासिका इत्यपि वक्तुं शक्नुमः। सहित इति उत्तरपदलोपस्य विधानं कृत्वा मुखनासिका इत्यपि वक्तुं शक्नुमः। समीचीनम्। ततः मुखसहितनासिकया सूत्रार्थं पश्यन्तु। मुखसहितनासिकया उच्चार्यमाणः वर्णः, वर्णः नाम वचनः इत्येव। वर्णः अपि वचनः एव भवति खलु, नाम कुतः उच्चार्यते खलु, सः अपि तस्यापि उच्चारणं भवति खलु। यतः वचनः इत्यस्य कः अर्थः अवगतः अस्माभिः? उच्चार्यते इति वचनः अथवा उच्यते इति वचनः इति। अतः मुखसहितनासिकया नाम यस्य वर्णस्य उच्चारणं मुखेन अपि भवति नासिकया अपि भवति इत्यर्थः। युगपत् उभयोः मुखनासिकयोः प्रयोगेण यस्य वर्णस्य तत्र उच्चारणं भवति इति। मुखसहितनासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः स्यात् इति। नाम तादृशस्य वचनस्य यः मुखेन अपि उच्चार्यते नासिकया अपि उच्चार्यते सः वर्णः अनुनासिकसंज्ञः भवति इत्यर्थः। अहम् उच्चार्य दर्शयामि वा भवतां कृते? पश्यन्तु। अ इति केवलेन मुखेन एव उच्चारितः मया वर्णः। पुनः उच्चारयामि। अ। इदानीम् एतम् एव अवर्णं मुखेन अपि उच्चारयामि, नासिकया अपि उच्चारयामि। दीर्घम् आ, इ, उ, एते वर्णाः, एते स्वराः मया सर्वेपि मुखेन अपि उच्चार्यमाणाः वर्तन्ते, नासिकया अपि उच्चार्यमाणाः वर्तन्ते। नाम मुखसहिता नासिका एतेषां वर्णानाम् उच्चारणाय मया प्रयुज्यमाना वर्तते। समीचीनम्। अतः तादृशः वचनः अथवा तादृशः उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः भवति इत्युच्यते इति सूत्रस्य अर्थः। अस्तु, अग्रे किं कथयति व्याख्याता तत् पश्यामः। पश्यन्तु। मुखञ्च नासिका च इति द्वन्द्वस्तु न। नाम मुखनासिका इत्यस्य अस्माभिः यः विग्रहः कृतः तद्विषये कथयति। नाम मुखञ्च नासिका च इत्येवं प्रकारेण अत्र द्वन्द्वसमासः नावगन्तव्यः। नाम अत्र शाकपार्थिवादीनाम् इत्यनेन उत्तरपदलोपि तत्पुरुषभेदः एव अत्र ज्ञातव्यः। द्वन्द्वसमासम् अत्र कर्तुं न शक्नुमः। कुतः? कश्चन वदेत्, किमर्थं भोः उत्तरपदलोपाश्रयणम् अत्र कर्तव्यं? द्वन्द्वसमासः स्वीक्रियताम्। द्वाभ्यां खलु उच्चारणं भवतां कृते अपेक्षितं। कस्यचित् अनुनासिकस्वरस्य उच्चारणाय द्वयोः अपि अपेक्षा अस्ति खलु। अतः द्वन्द्वसमासः एव अत्र स्वीक्रियताम्। द्वन्द्वसमासेनापि निर्वाहः भवितुम् अर्हत्येव खलु। समीचीनम्। इति चेत् तद् कथयन्नस्ति। नाम मुखञ्च नासिका च इति अत्र द्वन्द्वः नास्ति, न स्वीकर्तुं शक्यते। पृच्छति कुतः? न वयम् अस्माकं मनसि जायते शङ्का, कुतः, किमर्थं द्वन्द्वसमासः स्वीकर्तुं न शक्यते? तत्र कारणं दर्शयति व्याख्याता अत्र अग्रे। द्वन्द्वसमासस्य च भवतां सामान्येन परिचयः स्यादेव इति अहं चिन्तयामि। यथा रामश्च कृष्णश्च रामकृष्णौ इति, सीता च लतिका च सीतालतिके इति खलु। एवमेव अत्रापि मुखञ्च नासिका च, अत्र यदि द्वन्द्वः क्रियेत तर्हि मुखनासिके इति स्यात्। अग्रे कथयति। तथा सति
द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति समाहारद्वन्द्वनियमात् सनपुंसकम् इति नपुंसकत्वे ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वत्वे मुखनासिकवचनः इत्यापत्तेः। एतत् सर्वं बोधयामि, सरलतया बोधयामि। यद्यपि व्याख्यात्रापि सरलतया एव उक्तम् अस्ति, तथापि अत्र आगतानि सूत्राणि भवद्भिः सर्वाणि न पठितानि अपि स्युः इति कृत्वा तेषां किञ्चित् परिचयात्मकदृष्ट्या एव उक्त्वा वयम् अग्रे गच्छामः। आपत्तिः का कृता नाम मुखं च नासिका च इति द्वन्द्वसमासः न स्वीकर्तुं शक्यते। अत्र तु उत्तरपदलोपी समासः यः च तत्पुरुषस्य भेदविशेषः वर्तते सः एव अत्र स्वीकर्तुं शक्यते। एवं खलु। अतः कथयति तथा सति यदि द्वन्द्वः स्वीक्रियते तर्हि एकं सूत्रम् अग्रे पठ्यते, द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति। तेन सूत्रेण तत्र एकवद्भावः क्रियते, द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन। समीचीनम्। अपि च यद्यपि अत्र तु सः व्याख्याता किं लिखितवान्, समाहारद्वन्द्वनियमात् इति। सत्यं, नाम समाहारे तत्र कश्चन नियमविशेषः उच्यते। तेन सूत्रेण किं नाम एकवद्भावः भवति, समाहारे तत्र एकवद्भावः नित्यतया भवति इति तत्र कश्चन नियमः उच्यते। यथा अस्य एकं प्रसिद्धम् उदाहरणं स्मारयामि भवतां कृते अस्य सूत्रस्य। पाणी च पादौ च, पाणिपादं तत्र एकवद्भावः भवति, अर्थात् एकवचनमेव श्रूयते, अपि च नित्यनपुंसकलिङ्गता श्रूयते। भवद्भिः सह प्रयोगः बहुधा श्रुतः स्यात्। पाणी नाम हस्तद्वयं, पाणिः पाणी पाणयः, एवमेव पादः पादौ पादाः एवम्। अतः पाणी च पादौ च पाणिपादम् इत्येव भवति, पाणिपादाः इति न भवति। एवं खलु। अतः तदेव नाम यदि अत्र वयं द्वन्द्वं स्वीकुर्मः तर्हि सूत्रं पश्यन्तु, द्वन्द्वश्च प्राण्यङ्गानां तत्र एकवद्भावः इत्युच्यते। अतः एव पाणी च पादौ च, पाणि हस्तद्वयमपि प्राण्यङ्गम् एव भवति, प्राण्यङ्गत्वेन एव परिगण्यते, पादद्वयमपि प्राण्यङ्गत्वेन एव परिगण्यते। अतः तादृशानां प्राण्यङ्गानां तत्र समाहारे एकवचनत्वं भवति इति तेन सूत्रेण उच्यते। समीचीनम्। एवमेव अत्रापि यदि द्वन्द्वः कृतः, नाम समाहारद्वन्द्वः कृतः, मुखञ्च नासिका च इति यदि उक्तं, तर्हि अत्रापि समाहारद्वन्द्वात् एकवद्भावः स्यात्। समाहारे सर्वदा एकवद्भावः एव भवति। एकवद्भावः स्यात्। अपि च अग्रे कथयति, पश्यन्तु, सनपुंसकम् इति नपुंसकत्वे, सनपुंसकमिति नाम समाहारे यः द्वन्द्वः सः नित्यनपुंसकलिङ्गे भवति इत्यपि कश्चन नियमः अग्रे अस्माभिः पठिष्यते। अतः तेन अत्र नपुंसकत्वं करिष्यते। तथा चेत् मुखनासिकम् इति स्यात्। तर्हि नाम मुखम् आदौ तु मूलशब्दः तत्र मुखनासिका इत्येव भवति। सनपुंसकम् इत्यनेन तस्य नपुंसकसंज्ञा क्रियते। ततः परम् एकं सूत्रम् इतोपि अस्माभिः पठिष्यते, ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण कथयति अग्रे, इति ह्रस्वत्वे, नाम इत्यनेन सूत्रेण मुखनासिका इति यः शब्दः समाहारद्वन्द्वे अस्माकं सविधे लब्धः वर्तते तस्य नपुंसकलिङ्गत्वात् ह्रस्वत्वम् अपि स्यात्। अर्थात् मुखनासिका इत्यस्मिन् शब्दे अन्त्यः यः वर्तते आकारः, तस्य आकारस्य स्थाने ह्रस्वः अ इति वर्णः आगच्छेत्। अग्रे तेन किं स्यात्, अग्रे पश्यति, मुखनासिकवचन इत्यापत्तेः। तर्हि मुखनासिकवचनः इति श्रूयेत इत्यर्थः। परन्तु सूत्रकारेण तु
तथा वचनं न पठितं। सः तु कथं सूत्रं पठितवान्? मुखनासिकावचनः, एवं रीत्या सः सूत्रं पठितवान् अस्ति। मुखनासिकवचनः इति सः सूत्रं न पठितवान् अस्ति। अतः सूत्रकारस्य मुखनासिका इति ककारोत्तरवर्तिनम् आकारं दृष्ट्वा वयम् अत्र जानीमः यद् अत्र समाहारद्वन्द्वः सूत्रकारस्य नेष्टः वर्तते। तेन तु अत्र उत्तरपदलोपः एव इष्टः वर्तते, तत्पुरुषस्थः। अतः उत्तरपदलोपं विधाय एव अस्माभिः तत्र मुखनासिका इति शब्दः साधनीयः। ततः तस्य तृतीयान्तस्य मुखनासिकया इति पदस्य वचन इत्यनेन शब्देन सह समासः कर्तव्यः। आहत्य तत्र मुखनासिकावचनः इति प्रयोगः साधनीयः। स एव च प्रयोगः अत्र प्रयोक्तुम् इष्टः वर्तते सूत्रकारस्य। यदि तु अत्र समाहारद्वन्द्वः स्वीकृतः तर्हि मुखनासिकावचनः इति न, अपि तु मुखनासिकवचनः इति प्रयोगः स्यात्, यस्तु सूत्रकारेण अत्र न व्यवहृतः। यद्यपि सत्यं कदाचित् मुखनासिकवचनः इति द्वन्द्वम् आदायापि तत्र अपेक्षितार्थस्य प्राप्तिः भवितुम् अर्हेत्, परन्तु सूत्रकारेण तथा न प्रयुक्तं। सः सूत्ररचनायां स्वतन्त्रः। स्वतन्त्रं च ऋषिं वयं नियन्तुं न शक्नुमः। स्वतन्त्रः ऋषिः स्वकीयायाः शास्त्रव्यवस्थायाः व्यवस्थापने सः नाम तस्य स्वातन्त्र्यं भवति इत्यर्थः। तर्हि किं कथयति? मुखनासिकवचन इत्यापत्तेः, नाम एतादृशी आपत्तिः स्यात्। आपत्तिः नाम प्राप्तिः स्यात्। तत्र तादृश अव्यवहृतस्य, नाम सूत्रकारेण अव्यवहृतस्य मुखनासिकवचन इति शब्दस्य प्राप्तिः अत्र स्यात्, या तु नापेक्षिता। अतः अत्र समाहारद्वन्द्वः अथवा द्वन्द्वः अत्र आश्रयितुं न शक्यते। अत्र तु अस्माभिः उत्तरपदलोपः एव आश्रयणीयः। अस्तु, अत्र यदि किञ्चित् भवतां परिचयः अस्ति, यथा द्वन्द्वश्च प्राणिदूरे सेनाङ्गानाम् इति सूत्रं वर्तते, सनपुंसकम् इति वर्तते, ह्रस्वो नपुंसके प्रातिपदिकस्य इति वर्तते, एतेषां सूत्राणां यदि किञ्चित् परिचयः भवतां वर्तते तर्हि निश्चयेन अत्र काश्चन अन्याः अपि शङ्काः भवतां मनस्सु उत्पद्येरन्, परन्तु तासां शङ्कानां समाधानं निश्चयेन एव समासप्रकरणे भविष्यति। तथापि विशिष्य भवताम् अत्रैव किमपि ज्ञातव्यम् अस्ति मया इति यदि स्यात्, भवन्तः वैयक्तिकरूपेण अपि प्रष्टुम् अर्हन्ति। अन्यथा समासप्रकरणं यावत् वयं प्रतीक्षामहे, तत्र सुतराम् अस्य विषयस्य अतीव सूक्ष्मतया स्पष्टीकरणं भवतु। एतावान् कश्चन विचारः मुखनासिकावचनोनुनासिकः इति सूत्रस्थः अत्र सम्पन्नः। ततः अग्रे किं कथयन्नस्ति व्याख्याता तत् पश्यामः। ननु अष्टादशभेदाः किं सर्वेषाम् अचाम् अविशिष्टाः? प्रश्नम् उत्थापयति। नाम पूर्वम् उक्तं खलु, स नवविधोऽपि प्रत्येकम् अननुनासिकत्वाभ्यां द्विधा इति उक्तं खलु। परन्तु कथं तथा? किं सः नवविधः अपि सः कः? सः अच् कः? सः स्वरः। सः यः स्वरः वर्तते नवविधः, तस्य ते अष्टादशभेदाः सर्वेषामपि भवन्ति वा? सर्वेषामपि अविशिष्टाः भवन्ति वा? अविशिष्टाः नाम न विशिष्टाः, अविशिष्टाः। विशिष्टशब्दस्य यद्यपि भिन्नार्थः भवति, अत्रापि तादृशः एव, नाम अभिन्नाः सन्ति वा?
अर्थात् अभिप्रायः एषः, नाम किं सर्वेषाम् अपि स्वराणाम् 18 भेदाः भवन्ति वा? अयुण् इत्यस्य अकारादारभ्य ऐ औच् इत्यस्य औ इति वर्णं यावत् किं सर्वेऽपि स्वराः ये प्रत्याहारसूत्रेषु परिगणिताः तेषाम् 18 भेदा एव भवन्ति वा? कथयति नेत्याः न तथा न, तत्तु पूर्वं सामान्येन उक्तं। किं नाम सः अच् नवविधः अपि सः अच् नवविधः अपि प्रत्येकम् अनुनासिक अननुनासिकत्वाभ्यां द्विधा भवति इति। तत् सामान्येन नियमः कृतः। तस्य नियमस्य कश्चन सङ्कोचः अत्र अस्माभिः ज्ञास्यते। नेत्याः अग्रे कथयति तदित्थं, मूले उक्तवान् खलु तदित्थं, तद् इत्थं नाम परिगणनम् इदानीं कर्तव्यम् अस्ति अस्माभिः। किं परिगणनं? यत् कस्मिन् स्वरे कस्य स्वरस्य कति भेदाः तत्र वर्तन्ते इति। कथयति इयता प्रबन्धेन यदचां भेदप्रपञ्चनं तद् इत्थं वक्ष्यमाणप्रकारेण व्यवस्थितं वेदितव्यम् इत्यर्थः। एषा पङ्क्तिः एषा पङ्क्तिः कस्याः मूलपङ्क्तेः अर्थः अस्ति इति चेत् तदित्थं, तावदेव यद् मूले उक्तं तदित्थम् एतस्य अर्थम् एवं कथितवान् कः? व्याख्याता। पश्यन्तु, रुचिकरशैल्या कथितवान्। पश्यन्तु, इयता प्रबन्धेन यत् अचां भेदप्रपञ्चनं नाम एतावत्, इयता नाम एतावता, प्रबन्धेन नाम एतावत् यत् प्रबन्धः यः एतावत्पर्यन्तं रचितः इतः पूर्वं कः नाम सः कः प्रबन्धः नाम किं प्रबन्धनम् एतावता कृतं? स्वरः ह्रस्वः भवति, दीर्घः भवति, प्लुतः भवति। केन उक्तम्? ऊकालोज्ह्रस्वदीर्घप्लुतः इत्यनेन। ततः सः स्वरः उदात्तः भवति, अनुदात्तः भवति, स्वरितः भवति इत्युक्तं खलु। अपि च किमुक्तं? स्वरितविषये अपि चर्चा कृता। अपि च किमुक्तं? सः पुनः एकस्मिन् पक्षे अनुनासिकः भवति, अपरस्मिन् पक्षे अननुनासिकः भवति इति यत् प्रबन्धनं कृतम्, अथवा यः प्रबन्धः एतावता रचितः कृतः इयता एतावत्पर्यन्तम् एतावांश्च तेन यत् अचां भेदप्रपञ्चनं, अचां नाम स्वराणां यत् भेदप्रपञ्चनं कृतं, प्रपञ्चनं नाम तस्य प्रतिपादनं अथवा व्याख्यानं यत् कृतं तद् इत्थं वक्ष्यमाणप्रकारेण व्यवस्थितं वेदितव्यं। तद् इत्थम् अर्थात् इत्थम् इत्यस्य अर्थं कथयति व्याख्याता। नाम वक्ष्यमाणप्रकारेण नाम अधुना वक्ष्यते, अचिरेण एव सः प्रकारः वक्ष्यते। इत्थम् अर्थात् इत्थम् अस्य पदस्य अस्य अव्ययस्य वस्तुतः अर्थः कः? अनेन प्रकारेण इति। तत्र थमु इति प्रत्ययः भवति, तत्सर्वं तद्धितेषु पठिष्यते। अतः वक्ष्यमाणप्रकारेण व्यवस्थितं वेदितव्यं, नाम तत्र काचित् व्यवस्था वर्तते। नाम कस्य स्वरस्य 18 भेदाः, कस्य स्वरस्य 18 भेदाः न, किञ्चित् न्यूनाः अपि भेदाः वर्तन्ते इति सर्वं तत्र व्यवस्थितरूपेण अस्माभिः अवगन्तव्यम् इत्यर्थः। समीचीनम्। अग्रे कथयति, मूले एव कथयति। पश्यन्तु, 18 भेदा इति अर्थात् मूले गत्वा द्रष्टव्यं। तदित्थम् एतदनन्तरं किम् उक्तवान्? पश्यन्तु, अ इ उ ऋ येषां वर्णानां प्रत्येकम् 18 भेदाः इति। अ इ उ ऋ एते आरम्भात् आद्याः 4 ये स्वराः भवन्ति, एतेषाम् 18 भेदाः भवन्ति। कुतः? यतः
एतेषां ह्रस्वत्वमपि भवति, दीर्घत्वमपि भवति, प्लुतत्वमपि भवति, उदात्तत्वमपि भवति, अनुदात्तत्वमपि भवति, स्वरितत्वमपि भवति, अपि च अनुनासिकत्वमपि भवति, निरनुनासिकत्वमपि भवति। एवं तत्र पक्षद्वये अपि 18 भेदाः अत्र एतेषां जायन्ते इत्यर्थः। समीचीनं। ते 9 भेदाः यथा अस्माभिः पूर्वं परिगणिताः ते बुद्धौ भवेयुः। तेषामेव अत्र साक्षात् वयं यदा द्विगुणितं कुर्मः तदा 18 भेदाः लभ्यन्ते इति। अतः पूर्वं कथम् एकैकस्य तत्र ह्रस्वदीर्घप्लुतपक्षे तत्र उदात्तम् अनुदात्तं स्वरितञ्च भेदमादाय 9 भेदाः परिगणिताः आसन्। ते अवश्यं बुद्धौ भवेयुः, ततः बुद्धिः नापसरेत् इति भवतां कृते विशेषेण अत्र उच्यते। अतः पुनः तेषाम् आवृत्तिं कुर्वन्नस्मि। उदात्तह्रस्वः, अनुदात्तह्रस्वः, स्वरितह्रस्वः, एवं दीर्घः अपि, अर्थात् उदात्तदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घः, एवं प्लुतः अपि। कर्तिजातः 6, प्लुतः उदात्तप्लुतः, अनुदात्तप्लुतः, स्वरितप्लुतः, एवं च 9 विधाः भेदाः तत्र अनुनासिकपक्षे निरनुनासिकपक्षे भवन्ति। एवं 9 भेदाः च अनुनासिकपक्षे भवन्ति। आहत्य 18 भेदाः भवन्ति। ते एतेषां भवन्ति। केषाम्? अ, इ, उ, ऋ येषां वर्णानाम् 18 भेदाः भवन्ति इत्यर्थः। अग्रे कथयति लृ वर्णस्य 12। नाम लृ अय्युण् ऋ लृक् इत्यत्र लृ इति यः वर्णः वर्तते तस्य 12 भेदाः भवन्ति। सद्यः अत्र लृ वर्णस्य लृ इत्येवमेव उच्चारणम् अहं कुर्वन्नस्मि। अस्य उच्चारणस्य विषये अचिरेण मया किञ्चित् कश्चन विशेषः वक्तव्यः अस्ति। लृतुलसानां दन्ताः इति उच्चारणविधायकशिक्षासूत्रपठनसमये तत्र वदिष्यामि। सद्यः प्रचलितं यद् उच्चारणं वर्तते लृ इति तदेव वदन्नस्मि। नूतनानां पाठकानां तत्र भवतां भ्रमः यथा न स्यात् तदर्थम्। अस्तु, तर्हि प्रत्याहारसूत्रेषु द्वितीयं सूत्रं यद् वर्तते ऋ लृक्, तत्र ऋ इति प्रथमः वर्णः, द्वितीयः यः वर्णः लृ सः अत्र उच्यमानः वर्तते, सः स्वरः च भवति। किं कथयति? लृवर्णस्य 12। कुतः? अग्रे कथयति दीर्घाभावात् इति। तत्र व्याख्यायां पश्यन्तु, तत्रापि कथयति दीर्घाभावादिति। नाम अस्य 12 एव भेदाः भवन्ति। कस्य? लृवर्णस्य। कुतः? यतः अस्य दीर्घः न भवति। संस्कृतवाङ्मये लृवर्णस्य दीर्घभेदः न सर्वथा भवति, सूत्रान् न भवति एव। किमर्थं न भवति इति यदि प्रश्नः बुद्धौ उत्तिष्ठति अस्माकं, तर्हि तत्र इदम् एकमेव समाधानं यत् अस्माकं संस्कृतभाषायां लृवर्णः न लृवर्णस्य दीर्घः न व्यवह्रियते। इदानीं कश्चन यदि पृच्छेत् यत् तत्र आङ्ग्लभाषायाः कश्चन वर्णः यथा श्रूयते सः वर्णः अस्माकं हिन्दीभाषायामपि नास्ति, किमर्थं नास्ति इति यदि पृच्छामः तर्हि किम् उत्तरं दद्मः? आम्, सः वर्णः अस्माकं भाषायां न व्यवह्रियते, अथवा सः शब्दः अस्माकं भाषायां न व्यवह्रियते, अस्माकं भाषायाः सा परिपाटी एव नास्ति इति कृत्वा न व्यवह्रियते इति तावदेव। समीचीनम्। अथ एवमेव अस्माकं संस्कृतभाषायां दीर्घः लृवर्णः न व्यवह्रियते इति कृत्वा तस्य दीर्घभेदः न भवत्येव। समीचीनम्। अतः दीर्घभेदः अस्य नास्ति इति कृत्वा अस्य आहत्य 6 भेदाः न्यूनाः भवन्ति, अर्थात् 12 एव भेदाः भवन्ति इत्यर्थः। समीचीनं। नाम तत्र उदात्त
दीर्घः अपि च उदात्तदीर्घः इत्येवं वा वदन्तु, अथवा उदात्तदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घः लृवर्णस्य, अपि च अनुनासिकदीर्घः, निरनुनासिकदीर्घः। एवमेव खलु? एवं वा न वा? नाम उदात्तदीर्घः नाम दीर्घलृवर्णः न भवति इति कृत्वा दीर्घपक्षे उदात्तदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घश्च इति अनुनासिकपक्षस्य त्रयभेदाः, अपि च अननुनासिकपक्षस्य त्रयः भेदाः, अर्थात् आहत्य षट् भेदाः एते भवन्ति। एते षट् भेदाः लृवर्णस्य न भवन्ति। कुतः? तस्य दीर्घः नास्ति इत्यतः। अतः कति भेदाः अवशिष्यन्ते इति चेत् ह्रस्वस्य षड्भेदाः, दीर्घस्य प्लुतस्य च षड्भेदाः एव अस्य अवशिष्यन्ते इत्यर्थः। समीचीनं। ह्रस्वस्यापि षड्भेदाः के? नाम उदात्तह्रस्वः, दीर्घह्रस्वः, प्लुतः ह्रस्वश्च इति अनुनासिकपक्षे त्रयः, निरनुनासिकपक्षे त्रयः। एवं प्लुते अपि उदात्तप्लुतः, अनुदात्तप्लुतः, दीर्घप्लुतः इति त्रयः भेदाः अनुनासिकपक्षे, त्रयः भेदाः निरनुनासिकपक्षे। एवञ्च आहत्य षट् च 12 भेदाः एव लृवर्णस्य भवन्ति इत्यर्थः। अतः अस्मिन् विषये अस्माभिः अत्र अवधानं सर्वदापि अग्रे कर्तव्यं, स्मर्तव्यञ्च भवतु। अग्रे किं कथयति व्याख्याता तत् पश्यामः। तथा च उदात्त लृकारः दीर्घः, अनुदात्त लृकारः दीर्घः, तदेव भेदान् परिगणयन् अस्ति। यद् मया अधुनैव परिगणितं तदेव व्याख्याता अग्रे कथयन् अस्ति। तथा च उदात्त लृकारदीर्घः, अनुदात्त लृकारदीर्घः, स्वरित लृकारदीर्घः, ते अनुनासिकाः त्रयः, अननुनासिकाः त्रयः इति षड्भेदानाम् अभावे सति ह्रस्वप्रपञ्चः, प्लुतप्रपञ्चः षड्विधः इति लृकारस्य 12 विधत्वम् एव इति भावः। अत्र नास्ति नूतनः विषयः। अधुनैव अस्माभिः सर्वापि चर्चा कृता। नाम आसामेव पङ्क्तीनां मया सरलतया पूर्वं भवतां कृते बोधाः नाम अवबोधनं कारितम्। अतः तदेव नाम लृवर्णस्य दीर्घभेदः भावात् साक्षात् षट् भेदाः न्यूनाः भवन्ति। अतः 12 एव भेदाः अवशिष्टाः भवन्ति इति तावानेव अभिप्रायः अत्र वर्तते। अस्तु, अग्रे किञ्च पङ्क्तयः अपि इमाः सरलाः एव सन्ति, भवन्तः निश्चयेन अवगन्तुमपि शक्नुवन्ति। अन्यथा अत्रत्यः अर्थः तु मया उक्तः एव सरलीकृत्य। भवतु, अग्रे किं कथयति। लृकारस्य दीर्घाभावे होतृलृकारः इत्यत्र सवर्णदीर्घे कृते होतृकारः इति ऋकारस्य एव तुल्यास्य सूत्रे अकस्सवर्णः इति सूत्रे च भाष्योदाहरणमेव प्रमाणम् इति। नाम कश्चन लृ वर्णसम्बद्धं तत्र दीर्घसन्धिविधायकं कार्यम् अत्र उपस्थापयन् अस्ति व्याख्याता। यद्यपि मूले एषः विषयः नास्ति, तथापि भवन्तः अवगन्तुं शक्नुवन्ति। सामान्यतया सन्धिज्ञानम् अस्माकम् अस्ति एव, अतः अत्र अवगमने अपि नास्ति क्लेशः। समीचीनं। नाम लृकारस्य दीर्घाभावे, नाम लृकारस्य दीर्घः न भवति इति अधुनैव अस्माभिः ज्ञातं। तर्हि तत्र होतृलृकारः
इति अनयोः सन्धिच्छेदः यदा क्रियते तदा प्रयोगः कः सिद्धः भवति? होतृकारः इत्येव प्रयोगः सिद्धः भवति। कथम् इति कथयति नाम यथा दैत्य अरिः इति मेलनेन दैत्यारिः इति खलु प्रयोगः भवति, तद्वद् होतृकारः इत्यत्रापि मेलनेन होतृकारः इत्येव भवति इति कथयति। अग्रे कथं भवति इति, होतृकारः इत्यत्र सवर्णदीर्घे कृते नाम सवर्णदीर्घः अत्र क्रियते। होतृकारः इति नाम सवर्णदीर्घे कृते होतृकारः इत्येव लभ्यते इति कथयति अग्रे। इति ऋकारस्य एव तुल्यास्य सूत्रे नाम एकं सूत्रमग्रे पठिष्यते अस्माभिः, तुल्यास्य प्रयत्नं सवर्णम् इति। तुल्यास्य सूत्रे अकस्सवर्णे इति सूत्रे च भाष्योदाहरणमेव प्रमाणम् नाम भाष्ये तथा उदाहरणं तत्र उक्तं वर्तते इति। नाम लृवर्णस्य दीर्घः न भवति इति। तर्हि होतृ अपि च लृ अनयोः उभयोः सवर्णदीर्घसन्धिं कृत्वा यथा दैत्य अरिः इत्यत्र अनयोः सवर्णदीर्घं कृत्वा आ इति भवति, तर्हि अत्रापि सवर्णदीर्घं कृत्वा होतृकारः इति सवर्णदीर्घयुक्तः प्रयोगः कथम् आगतः? लृ वर्णः तत्र दीर्घत्वेन किमर्थं न श्रूयते? होतृकारः इति कुतः न श्रूयते इति चेत् संस्कृतवाङ्मये दीर्घः लृवर्णः नास्त्येव इति पूर्वमेव अस्माभिः स्पष्टीकृतं वर्तते। तथापि होतृ इति ऋकारान्तस्य अपि च लृकारः इति लृकारादेः च सवर्णदीर्घः यदा क्रियते तदा दीर्घ ऋवर्णः एव श्रूयते। समीचीनं। होतृलृकारः इत्यत्र यदि सवर्णदीर्घसन्धिः कर्तव्यः तर्हि दीर्घ ऋ इत्येव एवमेव तत्र श्रवणं भवति, अर्थात् होतृकारः इत्येव भवति। लृकारः तत्र सवर्णदीर्घत्वं स्वीकृत्य आगन्तुं न शक्नोति। कुतः? तस्य तु दीर्घभेदः एव नास्ति इति। अनयोः उभयोः स्थाने दीर्घः ऋवर्णः एव भवति इति। कथमेतदुच्यते इति चेत् तद् कथयति अग्रे। तुल्यास्य सूत्रे अर्थात् तुल्यास्य प्रयत्नं सवर्णम् इत्यस्मिन् सूत्रे अकस्सवर्णे दीर्घः इति सूत्रे च भाष्योदाहरणमेव अत्र प्रमाणं वर्तते। नाम भाष्ये तथा उदाह्रियते तदेव च अत्र प्रमाणम् अस्ति इत्यर्थः। यद्यपि अस्मिन् विषये अस्माभिः अग्रे इतोपि पठनीयम् अस्ति, ज्ञातव्यं वर्तते। वयं तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र एकं वार्तिकं पठिष्यामः। ऋलृवर्णयोर्मिथः सावर्ण्यं वाच्यम् इति। तेन लृवर्णस्य च सवर्णसंज्ञा भवति। अतः अकः सवर्णे दीर्घः इत्यत्र इति सवर्णदीर्घसन्धिविधायकस्य सूत्रस्य प्रवृत्तिद्वारा तत्र होतृलृकारः इत्यत्र पूर्वपरयोः स्थाने ऋवर्णस्य एव दीर्घः कश्चन भेदः तत्र एकादेशेन आयाति इति एतं विषयं वयं तत्र ऋलृवर्णयोर्मिथः सावर्ण्यं वाच्यम् इति अपि च अकस्सवर्णे दीर्घः इति सन्धिविधायकं सूत्रं च पठित्वा वयं विस्तरेण अग्रे पठिष्यामः। मूले एव तत्र होतृकारः इत्यस्य प्रयोगस्यापि चर्चा अग्रे भविष्यति, अतः विस्तरेण तत्र ज्ञानं भविष्यति, तत्र तु चिन्ता एव नास्ति। तथापि अत्र व्याख्यातुः एतस्य वचनस्य प्रयोजनं किम् अस्ति नाम लृवर्णस्य दीर्घः भेदः नास्ति इति कृत्वा तत्र होतृ लृ अनयोः सवर्णदीर्घः यदि कर्तव्यः तर्हि तत्र कदाचित् भवन्तः दीर्घत्वेन लृवर्णस्य एव प्रयोगं न कुर्युः, अपि तु दीर्घत्वेन तत्र ऋवर्णः एव भवति इति कञ्चन पठिष्यमाणं विचारम् आदाय तद्विचारसम्बद्धानि बीजानि अस्माकं बुद्धौ उत्पादयन् अस्ति व्याख्याता। अस्तु, अस्मिन् विषये अग्रे अपि स्पष्टाः कर्तव्याः सन्ति विषयाः।
एतावता इतः यद् गृहीतुं शक्यते अथवा मूलपङ्क्तेः व्याख्यातुः तत्र कः अभिप्रायः इति यावद् गृहीतुं शक्यते तावद् गृह्यतां। विशेषेण तु अग्रे विषयः स्पष्टः भविष्यति। भवतु नाम अग्रे किं कथयति तद् एकवारम् अस्माभिः अस्ति द्रष्टव्यम्। तत्र कथयति अथ अणुदित्सवर्णस्य चाप्रत्ययः इति। नैव अहं तु बहु अग्रे गतः, पूर्वमेव अस्ति। किं भाष्योदाहरणमेव प्रमाणम् इति उक्तम्। अस्तु, अग्रे कथयति स्थूलाक्षरैः व्याख्याता ह्रस्वाभावादिति। मूले पश्यन्तु, एचामपि 12 तेषां ह्रस्वाभावात्। नाम एचाम्, एचः के सन्ति? ए ओ ऐ औ, एते 4 वर्णाः एचः सन्ति। अतः तेषाम् एचाम् अपि तथैव 12 भेदाः भवन्ति, यथा लृवर्णस्यापि 12 भेदाः भवन्ति स्म। परन्तु लृवर्णस्य 12 भेदास्तु तत्र तस्य दीर्घः न भवति इति कारणात् आसन्। एचां तु 12 भेदाः तेषां ह्रस्वाः न भवन्ति इति कारणात् भवन्ति इत्यर्थः। एवं किल? अतः तद् मूले उक्तं तेषां ह्रस्वाभावात्। नाम एतेषां 12 भेदाः कुतः? नाम एतेषां ह्रस्वभेदाः न भवन्ति इत्यर्थः। समीचीनं कथयति अग्रे। अस्तु, तत्र आदौ तर्हि परिगणनमेव कुर्मः। ह्रस्वाः यदि न जाताः तर्हि कति न्यूनाः जाताः? ह्रस्व उदात्तः, उदात्तह्रस्वः, अनुदात्तह्रस्वः, तत्र स्वरितह्रस्वः। एते 3 भेदाः अनुनासिकपक्षस्य। पुनश्च 3 अस्य एव 3 भेदाः निरनुनासिकपक्षस्य। आहत्य 6 भेदाः अत्र सम्पन्नाः भवन्ति। अतः 6 भेदानाम् एतेषां तत्र नाम न्यूनता जायते। अतः एतेषां तत्र उदात्तदीर्घः, अनुदात्तदीर्घः, स्वरितदीर्घः, एते 3 अनुनासिकपक्षे, 3 निरनुनासिकपक्षे, अर्थात् 6। पुनश्च प्लुत, उदात्तप्लुतः, अनुदात्तप्लुतः, स्वरितप्लुतः इति 3 भेदाः अनुनासिकपक्षे, 3 निरनुनासिकपक्षे। एते च 6 आहत्य 12, अर्थात् 12 एव भेदाः एतेषाम् अचां भवन्ति इत्यर्थः। समीचीनम्। अयमपि विषयः स्पष्टः। अग्रे किं कथयति तत् पश्यन्तु। यद्येचो, यदि एचः विभज्य पठामि चेत् व्याख्यायाः पङ्क्तिं, यदि एचः ह्रस्वाः स्युः, नाम ह्रस्ववर्णाः स्युः, तर्हि वर्णसमाम्नाये त एव लाघवात्, ते एव लाघवात्, एवं रीत्या सन्धिः अस्ति। ते एव लाघवात् अ इ उ इत्यादिवत् पठ्येरन् इति। एवं खलु? तत्र युक्तिः प्रदर्श्यते। नाम एचां ह्रस्ववर्णाः तत्र न विवक्षिताः वर्तन्ते, न सन्ति एव इति तत्र सूत्रकारस्य व्यवहारः अपि ज्ञायते, अथवा प्रत्याहारसूत्राणि दृष्ट्वा अपि तथा ज्ञायते। किं पुनः पश्यन्तु। यदि एचः ह्रस्वाः स्युः, नाम एचः ये 4 वर्तन्ते, एचः ए ओ ऐ औ, तेषां यदि ह्रस्वाः अपि भेदाः स्युः तर्हि वर्णसमाम्नाये, वर्णसमाम्नायः नाम प्रत्याहारसूत्राणि, ते एव लाघवात्, नाम ते ह्रस्वभेदाः एव लाघवात्। कथम्? अ इ उ इत्यादिवत् पठ्येरन्,
नाम यथा अ इ उ एते ह्रस्वाः पठिताः वर्तन्ते, तर्हि येषां ते ह्रस्वभेदाः एव तत्र पठ्यन्ते स्म क्व प्रत्याहारसूत्रेषु। कथयति अग्रे, न तु दीर्घाः गौरवात्, परन्तु दीर्घाः न, ह्रस्वाः एव पठनीयाः आसन्। दीर्घाणां तु तत्र स्वयमेव ग्रहणं भवति स्म। तच्च ग्रहणमपि कथं भवति इति अग्रे ज्ञास्यते। तदर्थं सूत्रमेव एकम् आगमिष्यति अग्रे, अणुदितसवर्णस्य च प्रत्ययः इति खलु। न तु दीर्घाः, कुतः? गौरवात्। किमर्थं वृथा गौरवं कर्तव्यं दीर्घवर्णान् पठित्वा इति कथयति। अतः कथयति एतेनैव ज्ञायते, अतः अग्रे कथयति, अतः एचः ह्रस्वाः न सन्ति इति विज्ञायते। समीचीनम्। अन्यथा अ इ उ एतावत् इतिवत् ए अथवा ओ एतस्य कश्चन ह्रस्वः भेदः यदि भविष्यत् तर्हि तमेव तत्र पठति स्म इति प्रत्याहारसूत्रेषु इति। परन्तु तथा तु न तत्र पठितं। तत्र तु तेषां नाम इदमेव तत्र अभीप्सितम्, इदमेव विवक्षितं वर्तते यद् एतेषां ह्रस्वाः न सन्ति इति कथयति अग्रे। एवञ्च ह्रस्वप्रपञ्चषड्भेदाभावात् द्वादशविधत्वम् एव एचाम् इति भावः इति। नाम एतेषां ह्रस्वभेदाः न भवन्ति इति कृत्वा एतेषाम् आहत्य द्वादश एव तत्र भेदाः प्रकाराः भवन्ति इति तत्र ज्ञातव्यम् इत्यर्थः। समीचीनम्। अग्रिमपाठे अस्माभिः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं पठिष्यते। एतावता तावत् तत्र अद्य अस्माभिः मुखनासिकावचनोनुनासिकः इति सूत्रं पठित्वा तत्र स्वराणां भेदाः सूक्ष्मतया पठिताः ज्ञाताः। अत्रैव मङ्गलं क्रियते। एषः च षोडशः पाठः अस्माकम् अद्य अत्रैव च समाप्तिं याति। अग्रिमे पाठे मिलामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।